जय श्री राम। श्री हनुमान सहस्त्र नाम स्तोत्रम, जिसके पाठ से हर प्रकार की उपद्रव, भय, बाधा, तंत्र मंत्र का नाश होता है, जिसको श्रवण करने से हनुमान जी की परम कृपा और हमारे भीतर एक ऊर्जा का वास होता है, जिससे हमारे शत्रुओं का नाश और हमारे ऊपर हनुमान जी की परम कृपा प्राप्त हो जाती है। ये बड़ा दिव्य श्री हनुमत सहस्त्र नाम स्तोत्रम का पाठ नित्य करने से, श्रवण नित्य करने से आपके ऊपर हर व्याधि बाधा का नाश हो जाता है। बोले हनुमान जी महाराज की जय। सबसे पहले इस पाठ का विनियोग करना चाहिए हाथ में जल लेकर के, और कहना चाहिए कि ओम अस्य श्री हनुमत सहस्र नाम स्तोत्र मंत्रस्य श्री रामचंद्र ऋषि अनुष्टुप छंदाः श्री हनुमान महारुद्रो देवता ह्रीं श्रीं ह्रौं ह्रां बीजं श्रीं इति शक्तिः किलकिल बुबुकारेण इति कीलकं लंका विध्वंस नेति कवचं मम सर्वोपद्रव शांत्यर्थे मम सर्वकार सिद्ध्यर्थे जपि विनियोगः। उसके बाद ध्यान करना चाहिए। प्रतप्त स्वर्ण वर्णाभं संरक्तारुढलोचनं शुग्रीवादियुतं ध्यायेत पीताम्बर समावृतं गोस्पदीकृतावाराशिं पुच्छमस्तकमीश्वरं ज्ञानमुद्रां च बिभ्राडं सर्वालङ्कारभूषितं वामहस्तशमाकृष्ट दशास्याननमण्डलम् उद्यद्दक्षिणदोर्दण्डं हनुमन्तं विचिन्तयेत स्तोत्रम्। हनुमान् श्रीप्रदो वायुपुत्रो रुद्रो नयोजराः अमृत्युर्वीरवीरश्च ग्रामवासो जनाश्रयाः धनदो निर्गुणाकारो वीरो निधिपतिर्मुनिः पिङ्गाक्षवरदो वाग्मी सीताशोकविनाशनः शिवः सर्वः परो व्यक्तो व्यक्ताव्यक्तो धराधरः पिङ्गकेशः पिङ्गरोमा श्रुतिगम्यः सनातनः अनादिर्भगवान् दिव्यो विश्वहेतुर्नराश्रयाः आरोग्यकर्ता विश्वेशो विश्वनाथो हरीश्वरः भर्गो रामो रामभक्ताः कल्याणप्रकृतीश्वरः विश्वम्भरो विश्वमूर्तिर् विश्वाकारोऽथ विश्वपाः विश्वात्मा विश्वसेव्योऽथ विश्वो विश्वधरो रविः विश्वचेष्टो विश्वगम्यो विश्वधेयः कलाधरः पुलङ्गमः कपिश्रेष्ठो ज्येष्ठो विद्यो वनेचरः बालवृद्धो युवा तत्त्वं तत्त्वगम्यः शखाह्यजः जनासूनुर्व्यग्रो ग्रामस्यान्तो धराधरः भूर्भुवः स्वर्महर्लोको जनो लोकस्तपोव्ययः सत्यमोङ्कारगम्यश्च प्रणवो व्यापो कोमलः शिवधर्मप्रतिष्ठाता रामिष्ठः फल्गुनप्रियः गोस्पदीकृतवारिशः पूर्णकामो धरापतिः रक्षोघ्नः पुण्डरीकाक्षः शरणागतवत्सलः जानकी प्राणदाता च रक्षः प्राणापहारकः पूर्णः सत्यः पीतवासा दिवाकरसमप्रभः द्रोढहर्ता शक्तिनेता शक्तिराक्षसमारकः अछग्नो रामदूतश्च शाकिनी जीविताहरः बुभुकारः तारातिर्गर्वपर्वतमर्दनः हेतुस्वहेतोः प्रांशुश्च विश्वकर्ता जगद्गुरोः जगन्नाथो जगन्नेता जगदीशो जनेश्वरः जगत्स्थितो हरिः श्रीशो गरुडस्मयभयञ्जकः पार्थध्वजो वायुपुत्रः सुतपुच्छोऽमितप्रभः ब्रह्मपुच्छः परब्रह्मपुच्छो रामेष्टकारकः सुग्रीवादियुतो ज्ञानी वानरो वानरेश्वरः कल्पस्थायी चिरञ्जीवी प्रसन्नश्च सदाशिवः सन्मते सद्भक्तिर्मुक्तिमुक्तदः कीर्तिदायकः कीर्तिः कीर्तिप्रदश्चैव समुद्रः श्रीप्रदः शिवः उदधिक्रमणो देवः संसारभयनाशनः वालिबन्धन कृतद्विश्वभजेता विश्वप्रतिष्ठिताः लङ्कारिः कालपुरुषो लङ्केशगृहभञ्जनः भूतावासो वासुदेवो वसुस्त्रिभुवनेश्वरः श्रीरामरूपः क्रीडसस्तु लङ्काप्रासादभञ्जनः कृष्णः कृष्णस्तुतः शान्तः शान्तदो विश्वभावनः विश्वाभोक्तात्मारग्नो ब्रह्मचारी जितेन्द्रियः ऊर्ध्वगो लाङ्गुली लाङ्गुला हतराक्षसः समीरतनुजो वीरो वीरमारो जयप्रदः जन्मङ्गलः तदः पुण्यः पुण्यश्रवणकीर्तनः पुण्यकीर्तिः पुण्यगीतिर्जगत्पावन पावनः देवेशो मितरो माथ रामभक्तविधायकः ध्याता ध्येयो जगत्साक्षी चेता चैतन्यविग्रहः ज्ञानदः प्राणदः प्राणो जगत्प्राणः समीरणः विभीषणप्रियः शूरः
पिप्पलाश्रय सिद्धदाः सिद्धः सिद्धाश्रयः कालः कालभक्षकपूजिताः लङ्केशनि धनस्थायि लङ्कादाहक ईश्वरः चन्द्रसूर्याग्निनेत्रश्च कालाग्निप्रलयान्तकाः कपिलः कपीशः पुण्यरातिर्द्वादश राशिगाः सर्वाश्रयो प्रयेतात्मा रेवत्यादिनिवारकाः लक्ष्मणप्राणदाता च सीताजीवनहेतुकाः रामध्यायी हृषिकेशो विश्वभक्तो जटीबले देवा हरिदर्पः होता धाता कर्ता जगत्प्रभोः नगरग्रामपालश्च शुद्धो बुद्धो निरन्तरः निरञ्जनो निर्विकल्पो गुणातीतो भयङ्करः हनुमानश्च दुराराध्यस्तपः साध्यो महेश्वरः जानकीधन शोकत्थ तापहर्ता पराशरः वाङ्मयः सद्रूपः कारणं प्रकृते पराः भाग्यदो निर्मलो नेता पुच्छलङ्का विदाहकाः पुच्छबद्धो यातु धान रिपुप्रियाः छायापहारिभूतेषु लोकेशः सद्गतिप्रदाः प्लवङ्गमेश्वरः क्रोधसंरक्तलोचनाः क्रोधहर्ता तापहर्ता भक्ताभयवरप्रदः भक्तानुकम्पि विश्वेशः पुरोहुतः पुरन्दरः अग्निर्विभाव शूर्भास्वान् यमो निरितिरेव च वरुणो वायुगतिमान् वायुः कुबेर ईश्वरः रविचन्द्रः कुजः सौम्यो गुरः काव्यः शनैश्चरः राहुकेतुर्मरुद्धाता धाता हर्ता शमीरजः मशकीकृतदेवारिर्दैत्यारिर्मधुसूदनः कामः कपि कामपालः कपिलो विश्वजीवनः भागीरथी पदाम्भोजः सेतुबन्धः विशारदः स्वाहा स्वधा हविः कव्यं हव्यवाः प्रकाशकाः स्वप्रकाशो महावीरो मधुरो मितविक्रमाः उड्डीनोड्डीन् गतिमान् सद्गतिः पुरुषोत्तमाः जगद्धात्मा जगदन्तो ह्यनन्तरः विपाप्मा निष्कलोऽथ महान् महद् हङ्कृतेः खं वायुः पृथिवी चापो वह्निर्दिक्काल एकलः क्षेत्रज्ञः क्षेत्रपालश्च पल्वलीकृतसागरः हिरण्यमयः पुराडश्च खेचरो भूचरो मनो हिरण्यगर्भः सूत्रात्मा राजराजो विशाम्पतेः वेदान्तवेद्य उद्गीतो वेदाङ्गो वेदपारगः प्रतिग्राम्यसितः सद्यः स्फूर्तिदाता गुडाकरः नक्षत्रमालिभूतात्मा सुरभेः कल्पपादपाः चिन्तामणिर्गुणनिधिः प्रजाद्वारमनुत्तमाः पुण्यश्लोकः पुरारातिः मतिमान् शर्वरीपतेः किल्किलारावसन्त्रस्त भूतप्रेतपिशाचकाः ऋणत्रयहरः सूक्ष्मः स्थूलः सर्वगतिः पुमान् अपस्मारहरः स्मर्ता श्रुतिर्गाथा स्मृतिर्मनुः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं यतीश्वरः नादरूपं परं ब्रह्म पुरातनः एकोनेको जनः शुक्लः स्वयं ज्योतिर्नाकुलः ज्योतिर्ज्योतिरनादिश्च सात्विको राजसस्तमः तमोहर्ता निरालम्बो निराकारो गुडाकरः गुडाश्रयो गुडमयो बृहत्कायो बृहद्यसाः बृहद्धनुर्बृहत्पादो बृहन्मूर्धा बृहत्स्वनाः बृहत्कर्णो बृहन्नासो बृहद्बाहुर्बृहत्तनुः बृहद्गलो बृहत्कायो बृहत्पुच्छो बृहत्कराः बृहद्गतिर्बृहत्सेवो बृहल्लोकफलप्रदाः बृहद्भक्तिर्बृहद्वाञ्छा फलदो बृहदीश्वराः बृहल्लोकनुतो दृष्टा विद्यादाता जगद्गुरुः देवाचार्यः सत्यवादी ब्रह्मवादी कलाधरः सप्तपातालगामी च मलयाचलसंश्रयाः उत्तराशास्थितः श्रीशो दिव्यौषधिवशः खगाः शाखामृगः कपीन्द्रोऽथ पुराणः चञ्चुरोः प्रचतुरो ब्राह्मणो योगी योगिगम्यः परोवरः अनाथनिधनो व्यासो वैकुण्ठः पृथ्वीपतेः अपराजितो जितारातिः सदानन्द ईशिता गोपालो गोपतिर्योद्धा कलेस्फालः परात्परः मनोवेगी सदा योगी संसारभयनाशनः तत्त्वदाता तत्त्वज्ञस्त्वं तत्त्वप्रकाशकाः शुद्धो बुद्धो नित्ययुक्तो भक्ताकारो जगत्रथाः प्रलयोमित मायश्च मायातीतो विमत्सरः मायानिर्जितरक्षाश्च मायानिर्मितविष्टपाः मायाश्रयश्च निर्लेपो मायानिवर्तर्तकाः सुखी सुखप्रदो नागो महेशकृतसंस्तवाः महेश्वरः सत्यसन्धः
शर्भः कलिपावनाः रसोरसज्ञः सन्मानो रूपं चक्षुश्रुतिरवाः घ्राणं गन्धः स्पर्शनं च स्पर्शो कारमानगाः नेति नेतीति गम्यश्च वैकुण्ठ भजनप्रियः गिरिशो गिरिजाकान्तो दुर्वासाः कविरङ्गिराः भृगुर्वसिष्ठस्त्यवनो नारदस्तुम्बुरुर्हरः विश्वक्षेत्रं विश्वबीजं विश्वनेत्रं च विश्वपाः याजको यजमानश्च पावकः पितरस्तथा श्रद्धा बुद्धिः क्षमा तन्द्रा मन्त्रो मन्त्रहितासुरः राजेन्द्रो भूपतिरूढो माली संसारसारथिः नित्यः सम्पूर्णकामश्च भक्तकाम धुगुत्तमः गणपः केशवो भ्राता पिता माताथ मारुतिः सहस्रमूर्धा सहस्रास्यः सहस्राक्षः सहस्रपात कामजीत कामदहन कामः काम्यफलप्रदः मुद्रोपहारी रक्षोघ्नः चिते भारहरो बलः नखद्रष्टायुधो विष्णुभक्तो भक्ताभयप्रदाः दर्पः दर्पदो द्रष्टा शतमूर्तिर्मूर्तिमान् महानिधिर्महाभागो महाभर्गो महर्धिदः महाकारो महायोगी महातेजा महाद्युतेः महाकर्मा महानादो महामन्त्रो महामतेः महाशमो महोदारो महादेवात्मको विभो रुद्रकर्मा क्रूरकर्मा रत्ननाभः कृतागमः अम्भोघिन्लग्नः सिद्धः सत्यधर्मा प्रमोदनः जितामित्रो जयः सोमो विजयो वायुवाहनः जीवो धाता सहस्राशुर मुकुंदो भूरिदक्षिणाः सिद्धार्थः सिद्धदः सिद्धः संकल्पः सिद्धहेतुकाः सप्तपातालचरणः सप्तर्षिगणवन्दिताः सप्ताधिलङ्घनो वीरः सप्तद्वीपोरुमण्डलाः सप्ताङ्गराज्यसुखदाः सप्तमातृनिषेविताः सप्तलोकैकमकुटाः सप्तहोत्रः स्वराश्रयाः सप्त सामोपगीतश्च सप्तपातालसंत्रयाः सप्तछन्दोनिधिः सप्तछन्दः सप्तजनाश्रयाः मेधादः कीर्तिदः शोकहारी दौर्भाग्यनाशनः सर्ववश्यकरो गर्भदोषः पुत्रपौत्रदाः प्रतिवादी मुखस्तंभो रुष्टचित्तः प्रसादनः पराभिचारशमनो दुःखः बन्धुमोक्षदाः नवद्वारपुराधारो नवद्वारनिकेतनः नरनारायण स्तुत्यो नवनाथ महेश्वरः मेखली कवचे खड्गी भ्राजे जिष्णुसारथेः बहुयोजन विस्तीर्ण पुच्छः पुच्छः तासुराः दुष्टहन्ता नियमिता पिशाच ग्रह शातनाः बालनिग्रह विनाशी च धर्मनेता कृपाकरः उग्रकृत्यश्च उग्रवेग उग्रनेत्रः सत्क्रतुः शतमन्युसुतः स्तुत्यः स्तुतिः सुता महाबलाः समग्रगुणशाली च व्यग्रो रक्षो विनाशनः रक्षोऽग्निदा अवो ब्रह्मेश श्रीधरो भक्तवत्सलः मेघनादो मेघरूपो मेघवृष्टि निवारणः मेघजीवनहेतुश्च मेघश्यामः परात्मकः शमीरतनयो धाता तत्त्वविद्या विशारदः अमोघो मोघवृष्टिश्चाभीष्टदो निष्टनाशनः अर्थो नरतापहारी च समर्थो रामसेवकाः अर्तिधन्यो सुरारातिः पुण्डरीकाक्ष आत्मभूः शङ्कर्षणो विशुद्धात्मा विद्याराशिः सुरेश्वरः अचलोद्धारको नित्यः सेतु कृद्राभसारथिः आनन्दः परमानन्दो मत्स्यः कूर्मो निधिः सयाः वराहो नारसिंहश्च वामनो जमदग्निजः रामः कृष्णः शिवो बुद्धः कल्की रामः श्रेयो हरिः नन्दिभृङ्गी च चण्डी च गणेशो गणसेवितः कर्माध्यक्षः सुरारामो विश्रामो जगतीपतेः जगन्नाथः कपीशश्च सर्वावासः सदाश्रयः सुग्रीवादिस्तुतो दान्तः सर्वकर्माप्लवङ्गमः नखधारी तरक्षश्च नखयुद्धविशारदाः कुशलः सुगुणः शेषो वासुकिस्तः क्षकस्तथा स्वर्णवर्णो बलाढ्यश्च पुरुजेता घनाशनः कैवल्यदीपः कैवल्यो गरुडः पन्नगो गुरोः क्लीक्ली रावहतारातिर्गर्वः पर्वतभेदनाः वज्राङ्गो वज्रवक्त्रश्च भक्ता वज्रनिवारकाः नघायुधो मणिग्रीवो ज्वालामाली च भास्करः प्रौढप्रतापस्तपनो भक्ता तापनिवारकाः शरणं जीवनं भोक्ता नानाचेष्टोत्थचञ्चलाः स्वास्थ्यः दुःख शातनः पवनात्मजः पवनः पावनः कान्तो भक्ताङ्गशहनो बलः मेघनादरिपुर्मेघनादसंहृतराक्षसः क्षरोक्षरो विनीतात्मा
वानरेशः शताङ्गतेः श्रीकण्ठः शितिकण्ठश्च सहायः सहनायकाः अस्थूलस्तवनडोर्भर्गो देवसंसृतिनाशनः अध्यात्मविद्यासारश्चाप्याध्यात्मकुशलः श्रुधेः अकल्मषः सत्यहेतोः सत्यदाः सत्यगोचरः सत्यगर्भः सत्यरूपः सत्यपराक्रमः अञ्जनाप्राणलिङ्गं च वायुवंशोद्भवः श्रुते भद्ररूपो रुद्ररूपः शुरूपश्चित्ररूपधृका मैनाकवन्दितः सूक्ष्मदर्शनो विजयो जयाः क्रान्त दिङ्मण्डलो रुद्रः प्रकटीकृतविक्रमाः कम्बुकण्ठः प्रसन्नात्मा हृस्वनाशो वृकोदरः लम्बोष्टरः कुण्डली चित्रमाली योगविदाम्बरः विपश्चित कविरानन्द विग्रहो नल्पनाशनः फाल्गुनी शूनुर्व्यग्रो योगात्मा योगतत्परः योगविद्योगकर्ता च यो निर्दिगम्बरः अकारादिक्षकारान्तवर्णनिर्मितविग्रहः उलूखलमुखः सिद्धसंसुतः परमेश्वरः श्लिष्टजङ्घाः श्लिष्टजानु श्लिष्टपाढे शिखाधरः सुशर्मामितधर्मा च नारायणपरायणाः जिष्णुर्भविष्णुरोचिष्णुर्ग्रसिष्णुः स्थाणुरेव च हरे रुद्रानुकृद्वक्ष कम्पनो भूमिकम्पनः गुणप्रवाहः सूत्रात्मा वितरागः सुधिप्रियः नागकन्या भयध्वंसी कृतपूर्णः कपालभृतः अनुकूलोक्षयोपायो नपायो वेदपारगः अक्षरः पुरुषो लोकनाथ स्त्रयक्षः प्रभिर्दृढाः अष्टाङ्ग योगफलभो सत्यसन्धः पुरुष्टुताः श्मशान स्थाननिलयः प्रेतविद्रावडक्षमः पञ्चाक्षरपरः पञ्चमात्रिको रञ्जनो ध्वजः योगिनी वृन्दवन्दश्रीः शत्रुघ्नोऽनन्तविक्रमः ब्रह्मचारीन्द्रिय वपुर्धृतदण्डो दशात्मकाः अप्रपञ्चः सदाचारः शूरसेनो विदारकः बुद्धः प्रमोदः आनन्दः सप्तजिह्वपतिर्धरः नवद्वारपुराधारः प्रत्यग्रः श्यामगायनः षड्चक्रधामा स्वर्लोकभयह्रिन्मानदो मदः सर्ववश्यकरः शक्तिर्ननन्तोऽनन्तमङ्गलः अष्टमूर्तिर्धरो नेताविरूपः स्वरसुन्दरः धूमकेतुर्महाकेतुः सत्यकेतुर्महारथः नन्दिप्रियः स्वतन्त्रश्च मेखलीडमरुप्रियः लोहिताङ्गः समिद्वेहिनी षड्ऋतुः सर्व ईश्वरः फलभूकफलहस्तश्च सर्वकर्मफलप्रदाः धर्माध्यक्षो धर्मफलो धर्मो धर्मप्रदोऽर्थदाः पञ्चविंशतितत्त्वस्तारको ब्रह्मतत्परः त्रिमार्गवसतिर्भीमः सर्वदुष्ट निबर्हडाः ऊर्जः स्वामी जलस्वामी शूलिमाली निशाकरः रक्ताम्बरधरो रक्तो रक्तमाल्यविभूषणः वनमाली शुभाङ्गश्च श्वेतः श्वेताम्बरो युवा जयो जेयपरिवारः सहस्रवदनः कविः शाकिनी डाकिनी यक्ष रक्षो भूतप्रभञ्जनः सद्यो जातः काम गतिर्ज्ञानमूर्तिर्यशस्करः शम्भुतेजः सार्वभौमो विष्णुभक्तः प्लवङ्गमः चतुर्णवतिमन्त्रज्ञः पौलस्त्यबलदर्पः सर्वलक्ष्मीप्रदः श्रीमान् गदप्रियवर्धनः स्मृतिबीजं सुरेशानः संसारभयनाशनः उत्तमः श्रीपरिवारः श्रीभूरुग्रश्च कामधुकः सुधागतिर्मातरीश्वराम पादाब्जषट्पदः नीलप्रियो नीलवर्णो नीलवर्णप्रियः सुहृतः रामदूतो लोकबन्धुरन्तरात्मा मनोरमः श्रीरामध्यानकृद्वीरः सदा किं पुरुषस्तुतः रामकार्यान्तरङ्गश्च शुद्धिर्गतिर्नामयः पुण्यश्लोकः परानन्दः परेश प्रियसारथि लोकस्वामी मुक्तिदाता सर्वकारणकारणः महाबलो महावीरः पारावार गतिर्गुरुः तारको भगवान् स्त्राता स्वस्तिदाता सुमङ्गलः समस्तलोकसाक्षी च समस्तसुरवन्दितः श्रीता समेत श्रीराम पादसेवा धुरन्धरः इदं नाम सहस्रं तु योधीते प्रत्यहं नरः दुःखौघो नश्यते क्षिप्रं सम्पत्तिर्वर्धते चिरं वश्यं चतुर्विधं तस्य भवेत्येव न संशयः राजानो राजपुत्राश्च राजकीयाश्च मन्त्रिणः त्रिकालं पठ नादस्य दृश्यन्ते च त्रिपक्षताः अश्वत्थमूले जपतां नास्ति वैरीकृतं भयं त्रिकाल पठनादस्य सिद्धिः स्यात् करसंस्थिताः ब्राह्मे मुहूर्ते चोत्थाय प्रत्यहं यः पठे नराः कामुष्मिकान् सोऽपि लभते नात्र संशयः
संग्रामे सन्निविष्टानां वैरिविद्रावणं भवेत् ज्वरापस्मारशमनं गुल्मादिव्याधिवारणं साम्राज्यसुखसम्पत्तिदायकं जपतां नृणां य इदं पठते नित्यं पाठयित्वा समाहिताः सर्वान् कामानवाप्नोति वायुपुत्र प्रसादतः। जय जय श्री हनुमान, जय जय श्री सीताराम।